त्री विश्वनाथ मंगल स्त्रोत्र भक्तजनो भगवान विश्वनाथ का यह मंगल स्त्रोत्र काशी पीठाधीश्वर शंकराचार्य स्वामी महेश्वरानंद सरस्वती द्वारा विरचित है अत्यंत सुंदर यह विश्वनाथ मंगल स्त्रोत्र का नित्य पाठ करने वाले भक्त को भगवान काशी विश्वनाथ की अपार कृपा मिलती है गंगा धरम शशि किशोर धरम त्रिलोके रक्षा धर्म निटिल चंद्र धरम त्रिधरम भस्मा वधूलन धरम गिरिराज कन्या देव्यो वलो खानधर्म वरदं प्रपन्ने काशीश्वरं सकल भक्तजन आरती हारं विश्वेश्वरं प्रणतपालनभाम् रामेश्वरम् विजयदान विधानधीरम् गौरेश्वरम् वरदःस्तधरम् नमामः ോത്തമാകലലിതം ലളിതം വിശാലം തം മംഗലം ഗരളമീലം ലമീമുണ്ടമാല്യവലയോ ജ്വലമഞ്ജുലീലം लक्ष्मीश्वरार्चितपदाम्बुजमा भजमः दारित्र दुःखदहनम् कमनम् सुराणा दीनार्जितावदहनम् दमनम् रिपूणा दानं श्रियाम् प्रणमनं भुवनाधिपाना मानं सता वृषभवाह नमा नमामः श्रीत्रियष्णचन्द्रशरणम् रमणं भवान्याः स्वप्रपन्नभरणम् धरणम् धराया संसारभारहरणम् करुणम् वरेण्यम् सन्तापतापकरणम् कर वै शरण्यम् चण्डी चण्डि लवितुण्डधृताभिषेकम् श्रीकार्तिकेयकल नृत्यकलावलोकम् वरवाद्यमहोत्सवाढ्यम् सोल्लासहासगिरिजम् गिरिशम् तमीडे श्रीमोहिनी निविड रागभरोपगूढम् योगेश्वरेश्वर हृदम् भुजवा सरासम् सम्मोहनम् गिरिसुताञ्चित चन्द्रचूणम् श्रीवेश्वनाथमधिनाथमुपै नित्यम् आपाद्विनाश्यति समेद्धति सर्व विघ्ना प्रयान्ति विलयम् शुभमाद्युदे योग्याङ्गनाप्तिरतुलो तमपुत्रलाभो विश्वेश्वरास्तवमिमम् पठतु जनस्य वन्दे मोक्ति मा देगा छ चे तोर्णमेते स्वास्थ्यम अरुदा बितौ पये तिगृहं विद्या यशो विजय इष्ट समस्तला भवय

चिं चा प्रसेद देवी बहु दयालु श्री वेस्नाथय सं भक्तों ससाम बहु श्री काशी नैना शंकराचार्य देख चुना महेश स्वरे नग्रचिता स्तोत्रमाला शिवार्पिता इति काशी पीठात इसपर शंकराचार्य श्री स्वामी महेश्वरानन्द श्रीस्वामीमहेश्वरानन्दसरस्वती विरचितम् श्रीविश्वनाथमङ्गलस्तोत्रम् सम्पूर्णम्